लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं तत्पदं दर्शितं येन तस्मै श्री लक्ष्म्यायै नमः। ॐ अखण्ड विष्णु कायं व्यासेन चराचरं शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुं हरे हरे गुरु गुरु स्वाहा। ॐ सुदर्शनाय भो भो सुदर्शनं दुष्टं तारे तारे दुरितं हन हन पापं the the शत्रुमर्दनं कुरु कुरु स्वाहा। ॐ विष्णवे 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 शत्रुमर्दनं कुरु कुरु स्वाहा। गुलशनों की दुहाई, माता अंजनी की दुहाई, प्रताप पवन की दुहाई, महावीर की दुहाई, हनुमान की दुहाई, तो महावीर की दुहाई, भगवान विष्णु की दुहाई, भगवान विष्णु की दुहाई, भगवान विष्णु की दुहाई।